श्रीगुरुभ्यो नमः हरिः ओम् गणपतिगं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोदविश्वेदसादनं प्रणो देवी सरस्वती वाजेभिर्वाजनेवते धेनाम वित्रियवतो गुरुब्रह्मा गुरुविष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः श्रीमहागणाधिपतये नमः श्रीमहासरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम् सोमापराधाः येन सपत्नापदे भवन्तीन्द्राग्निभ्यामववादामहे तान् वृषभो रुद्रादित्यौपरिस्मृतं मोग्रं चेत्तारमधिराजमक्रन् अरवाञ्च इन्द्रममुतो हवामदेजो गोदिद्नदिद्यः इमं यज्ञम् अस्य गुरुवारिभो वज्रं ताम् देवीं वाचमजनयन्त देवास्तां विश्वरूपा प्रसवा वदन्ते सानो मन्त्रे समोर्जन्तुहानाथैरन्वाकस्मानुपतिष्ठतु अयमुहूर्तस्सुमुहूर्तोऽस्तु एतत्सुमुहूर्तकाले सूर्यादीनानवानाग्रहाणामत्यन्त आनुकूल्यता प्रसादसिद्धिरस्तु शुभमस्तु उत्तिष्ठन्तु बुद्धिसाजाः यतिपुं भार्गाः एतेषाम् अवरोधेन ब्रह्मकर्म समारभे प्राणायामे विनियोगः ओं भूः ओं भुवः ओं स्वः ओं महः ओं जनः ओं तपः ओं सत्यम् सवितृवरेण्यमर्धो देवस्य धीमहि धियो यो न प्रचोदयात् ओमापो ज्योतिर्समृतं ब्रह्मभूर्भुवस्सुवरो ममोपात्ता यजमानस्य पात समस्तदक्षेद्वारसि परमेश्वरमोद्यस्य परमेश्वर प्रीत्यर्थम् शुभे शोभने मुहूर्ते महाविष्णुनाग्ने प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीय प्रार्थे श्वेतवराहकल्पे देवस्वरमन्मन्त्रे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोर् दक्षिणदिग्भागे वायुव्य कृष्णा गोदावरी और मध्य प्रदेश गो क्षेत्रे गो निस्थले समस्त देवता गोब्राह्मण हरिहर गुरुजन संतो अश्विन वर्तमान व्यावहारिक चांद्रमान प्रभास मध्ये श्री विश्वावसनाम संवत्सरे दक्षिणागिने वर्ष ऋतौ श्रावण मासे कृष्णपक्षे अद्य षष्ट्यां तिथौ भृगुवासरे भृगुवासरे शुभनक्षत्रे शुभयोगे शुभकरणे एवं गुणविशेषण विशिष्टायां शुभतिथौ श्री परमेश्वरमुद्दिश्य श्री परमेश्वर प्रीत्यर्थं श्रीमान् श्रीमदः गोत्रोद्भवस्य समस्तानां सर्वेषां भक्तजनानां सकल आयुष्यादित्यर्थं सकल सुभिक्षितादित्यर्थं सिद्ध्यर्थम् अस्य यजमानस्य गोत्रोद्भवस्य कौण्डिन्यस्य गोत्रोद्भवस्य वीर मुरलीमोहन शर्मा नामधेयस्य यजमानस्य धर्मपत्न्याः कन्याकुमारी नामधेयवत्याः यजमानस्य तृतीयकुमारस्य शिवकुमार नामधेयस्य सहकुटुम्बानाम् अस्य यजमानस्य गोत्रोद्भवस्य कौण्डिन्यस्य गोत्रोद्भवस्य वीर श्रीनिवास शर्मा नामधेयस्य धर्मपत्न्याः गायत्री नामधेयवत्य यजमानस्य ज्येष्ठकुमारस्य वीर साई प्रणव शर्मा नामधेयस्य कनिष्ठकुमारस्य वीर फणेन्द्र शर्मा नामधेयस्य सहकुटुम्बानां कौण्डिन्यस्य गोत्रोद्भवस्य वीर प्रताप शर्मा नामधेयस्य धर्मपत्न्याः उषा किरण्मयी नामधेयवत्याः यजमानस्य कुमारस्य वीर साई चरण नामधेयस्य सहकुटुम्बानां भारद्वाज गोत्रोद्भवस्य नागेश्वरराव शर्मा नामधेयस्य तद्धर्मपत्न्याः रेवती नामधेयवत्याः सहकुटुम्बानां यमनग्निगोत्रोद्भवस्य नरसिंहराव नामधेयस्य धर्मपत्न्याः गोपाल कृष्णा शर्मा नामधेयस्य धर्मपत्न्याः कविता नामधेयवत्याः यजमानस्य कुमारस्य निखिल नामधेयस्य यजमानस्य कुमार्याः नेहा नामधेयवत्याः सहकुटुम्बानां मौद्गिल्यस्य गोत्रोद्भवस्य एन्वीएस प्रसाद नामधेयस्य धर्मपत्न्याः सुब्बलक्ष्मी नामधेयवत्याः यजमानस्य नलिनीमोहन नामधेयस्य निहारिका नामधेयवत्याः नागा सर्वाणि नामधेयवत्याः नागदामिनी नामधेयवत्याः सहकुटुम्बानां कौण्डिन्य गोत्रोद्भवस्य वेंकटेश्वरराव नामधेयस्य धर्मपत्न्याः सीता महालक्ष्मी नामधेयवत्याः वड्डीकासुरी नामधेयस्य धर्मपत्न्याः उषाप्रिया नामधेयवत्याः वर्षाश्री फणि नामधेयस्य मानसा नामधेयवत्याः मेधाश्री नामधेयवत्याः सहकुटुम्बानां शबरी गोत्रोद्भवस्य पुष्पलता नामधेयवत्याः कुमार्याः लक्ष्मी भावानी नामधेयवत्याः कुमारस्य गिरीश कुमार नामधेयस्य सहकुटुम्बानां पालविल्ली गोत्रोद्भवस्य सुब्रह्मण्यं नामधेयस्य धर्मपत्न्याः लक्ष्मीकान्तम्म नामधेयवत्याः यजमानस्य शांति देवी नामधेयवत्याः सहकुटुम्बानां नागोल गोत्रोद्भवस्य गोविंदो नामधेयस्य धर्मपत्न्याः भारती नामधेयवत्याः सहकुटुम्बानां हरित गोत्रोद्भवस्य रजनीकांत नामधेयस्य किरणमयी नामधेयवत्याः वसिष्ठ नामधेयवत्याः सहकुटुम्बानां हरित गोत्रोद्भवस्य रविकुमार शर्मा नामधेयस्य धर्मपत्न्याः स्वाति नामधेयवत्याः सहस्रा नामधेयवत्याः सहकुटुम्बानां हरित गोत्रोद्भवस्य उषाराणी नामधेयवत्याः सहकुटुम्बानां पौंडरिका महर्षि गोत्रोद्भवस्य श्रीनिवास धर्मपत्न्याः लावण्या नामधेयवत्याः साईचैतन्य नामधेयस्य कुमार धर्मपत्न्याः सूर्या कुमारी नामधेयवत्याः सहकुटुम्बानां शिवगार साईराम धन्वंतरी कौशिक सगोत्रोद्भवस्य अशोक कुमार नामधेयस्य धर्मपत्न्याः वैदेही नामधेयवत्याः सहकुटुम्बानां पोस्टवाल गोत्रोद्भवस्य निलेश नामधेयस्य